अंगाध्यास्तकलयदेदादन्नाद्भो नमस्ते स्वाभ्यां मे भगवान बुद्ध ब्रह्मणः विद्यव्राम देवनागमे वैवस्वामे हमारे भारत से पदकंडे बोले पूर्वोदयं कायं भायां भवयस्मात् समास्य नक्षत्रवेदना दशता नक्षत्रे उम्बरागोजास्य गणे नामधेय सेवः मूल वस्तु देवता प्राप्त कर्मालु कर्मदेव कर्मांगे मूल वस्तु देवता प्राप्त गुरुदेवता कुलदेवता इष्टदेवता ग्रामदेवता कुटुंबदा देवदेवता सर्वस्वरूपी सर्वे सर्वरत्ने देवताय नमस्ते महाकाय पूरितुनद्वा तस्मिन् देवा सारे महाविष्णु नाम नमस्यामि सर्वं निर्विघ्नं अपौपस्पृश्य निर्भानसिन्धाय वेदथा घेतहास्य अंगुष्ठपर्वातकांगर्भांगरीत्वा अंतरयोरक्षस्व अंतरादयः अंतरयोरक्षस्वंतरादयः अपौपस्पृश्य अंगारानग्नोधाय प्रक्षाल्याच्चोत्तवनेमियोगः सविदत्वा उत्पन्नचित्रेण होर्यस्य रक्तिभिः ग्रन्थिं विशुद्ध्य प्रोक्ष्य अंगारानग्नोधाय ॐ भूर्भुवस्सुरविजाच्य प्रतिष्ठाप्य दक्षिणहस्ते शुक्रं गृहीत्वा मूलेन मूले मध्येन मध्ये अग्रेण अग्रे यन्त्रं सहस्रारम्भणमन्त्रेण आद्यम् अष्टद्रव्येन अधिकारं कृत्वा पुनरभिगार्य अग्न्याद्यो मध्ये नीत्वा ओं भू स्वाहा निषेधं नमः ओं भू स्वाहा वायुवेदं नमः स्वस्वाहा सूर्यादि नमः भूर्भुवस्वाहा प्रजापतये नमः अग्न्यलङ्करणे विनियोगः स्वाहा नमस्कार दातवे अग्ने ब्रह्मदागणो स्नातं भवदेवागणान् स्वादागणमन्यमानमि दातवे गोलस्मानलेदाभ्रज्ञमोक्यां कृष्णैतं गुरुवेदादवेदलोकमध्यं नमस्कारम् अस्मिनं तपत्नं वीरवन्तं गोमन्तं दैमनरे स्वस्ति ॐ गीतायै स्वाहा ॐ गीतायै स्वाहा ॐ गणायै स्वाहा ॐ विष्णुवे स्वाहा ॐ विष्णुराजायै स्वाहा ॐ अग्ने वैश्वानसकलवनयोगिरवसान्त्वेन एहे भगवन्नागत्याविश्वानामावाहिष्ये आवाहितो भव यात्पुरभुव सुप्रसन्नो भव भेदादानिचन्द्रो वैश्वानात्मैलालीधान्योदिशोदय स्वाहा आवाहये चीक्रान्यः ध्यायामि स्वाहा ध्यानकरयामि स्वाहा आवाहयामि स्वाहा वामकरयामि स्वाहा आसुन्दरयामि स्वाहा स्वागुन्दरयामि स्वाहा आधारञ्जवासुन्दरयामि स्वाहा अन्धान्दरयामि स्वाहा अक्षरान्दरयामि स्वाहा महायज्ञेश्वराय महा आद्यो बार महानिवेदन स्वाहा भू स्वाहा पूर्वस्वाहा प्रजापतये नमः मूलदेवतांपाद्य गुरुभ्यो स्वाहा गणपतये स्वाहा पंपत्नाय स्वाहा ओं दीव्राय स्वाहा वायुन्याय स्वाहा नंदाय स्वाहा भगवत्याय स्वाहा कामरूपिणे स्वाहा उग्राय स्वाहा सत्याय स्वाहा तेजोक्ति स्वाहा विघ्नाय स्वाहा योगवीरपद्मासनप्रणप्रविदान्यानि जगन्नाथाय महागणपतये मद्विद्यावाहिषे एकदन्ताभ्यमकरन्दाशृण्वोद्भोर्यादक्षरानादा नत्राकृता भासाङ्कुशनागोप्रमोषो देवपद्मासनो भूतो भूतेन्द्राय एकदन्ताभ्यमकरन्दाशृण्वोद्भोर्याद नोन्दिभोर्याद महागणपतये नमः नवलक्ष्मीपूजां देवराय स्वाहा वायुन्याय स्वाहा नन्दाय स्वाहा भूतत्याय स्वाहा कामरूपिणे स्वाहा उग्राय स्वाहा सत्याय स्वाहा तेजोक्ति स्वाहा विघ्नात्मने स्वाहा विघ्नेश्वराय स्वाहा योगवीरपद्मासनप्रणप्रविदान्यानि आवाहयामि महागणपतये नमः अग्निमध्ये ध्यायामि स्वाहा ध्यानं निर्वहयामि स्वाहा वायामि स्वाहा आसनं निर्वहयामि स्वाहा स्वागं निर्वहयामि स्वाहा आधारस्य वाद्यं निर्वहयामि स्वाहा क्षणज्ञं निर्वहयामि स्वाहा आदमनं निर्वहयामि स्वाहा प्रधानं निर्वहयामि स्वाहा वेदं निर्वहयामि स्वाहा ओम गन्धं निर्वहयामि स्वाहा अक्षरं निर्वहयामि स्वाहा पुष्पान् निर्वहयामि स्वाहा दीपं निर्वहयामि स्वाहा धूपदीपान् धूपदीपान् समर्पयामि आवाहयामि महागणपतये अग्निमध्ये आद्योपार महानिवेदन स्वाहा भूर्भुवस्वाहा प्रजापतये नमः मूलदेवतांपाद्य गुरुभ्यो नमः गणपतये नमः अग्निस्वस्तिकामध्ये आवाहिता महागणपतये नमः ध्यानावाहनादि षोडशोपचार पूजा संस्कृतं ध्यमाना अन्वायद्रव्येण पूर्वाज्यापराध्यक्षस्तद्भिः एकैकसङ्ख्यायां सहस्रसङ्ख्येन परिगणिता यजमानस्य प्रतिवारं दोषनिवारणार्थं दिनेन लक्ष्मीवारणार्थं महालक्ष्मीता पूर्णानुग्रहप्राप्त्यर्थम् आयुष्यपूर्ण आयुरारोग्यप्राप्त्यर्थम् अग्निमध्ये महागणपतये महागणपतये नमः ओम अपराध्यवमेयोगः ओम ओम स्वाहा स्वाहा ओम ओम
यजमानाय स्वाहा स्वाहा महागणेनमः ओम ओम ह्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं यजमानाय स्वाहा स्वाहा महागणेनमः ओम ओम ह्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं यजमानाय स्वाहा स्वाहा महागणेनमः ओम ओम ह्रीं ह्रीं क्लीं ग्लौं गणपतये वरवरद सर्वजनं यजमानाय स्वाहा स्वाहा महागणेनमः ओम ओम अयासे स्वाहायासे नमः रुद्राय स्वाहा रुद्राय नमः रुद्राय विष्णवे स्वाहा रुद्राय विष्णवे नमः अयासे अग्नि भगवानंद प्रादिता जमनियोगः अयासे अग्नि सानवेदुष्टमयासि अयसा वेदा कृतं स्वाहा अग्ने अयसायं नमः इदं पठ्यते दानयतु मूलस्वां रेस्वाहा नमः भो स्वाहा नमः स्वाहा भाई नमः स्वाहा पूजा नमः भो स्वाहा चंद्रमा पूजा
ಮಾತೆ ಎಲ್ಲ ಬಂದೆ ಓಂ ಸ್ವಸ್ತಿ ಮೇಧ ಯಶಃ ಪ್ರಜ್ಞಾ ವಿದ್ಯಾ ಬುದ್ಧಿಂ ಶ್ರಿಯಂ ಬಲಂ ಆಯುಷ್ಯಂ ತೇಜಃ ಆರೋಗ್ಯಂ ದೇಹಿ ಮೇ ಗಣನಾಯಕ ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्तानशृण्वन्नस्य भोगनिर्मावायामि भवनिर्मावायामि स्वागनिर्मावायामि भूर्भस्वामहानिर्मावायामि स्थापयाम्बूयामि महागणपतये नमः ध्यायामि ध्यानं द्रव्यामि आवाहयामि आवाहनद्रव्यमादं वागनं वादारं द्रव्यामि गन्धं द्रव्यामि अक्षां द्रव्यामि पुष्पान् द्रव्यामि श्वेतचित्रान् धर्मान् ज्ञानान् वैराग्यान् ऐश्वर्यं विद्यान् मामात्मने नमो ज्ञानात्मने नमः प्रभाय ओं महालक्ष्मी नमः घनमरमान् पीताम्बरान् निर्मल दिव्यान् लेपान् विरूपान् निर्दान् वाञ्छितात् प्रायन्म गम्बुग्रीवान् मरित्यान् शुभदान् लोकमात्रेण दैत्यदत्पान् निर्मसुराजुरपूजिताय नमः श्री महालक्ष्मी नमः नाम पूजां समर्पयामि योगपीठपद्मासनाय नमः स्वर्णपीठपूजां समर्पयामि ये भगवन्नागताय च महालक्ष्मी नमः स्वस्तिका मध्ये ओमां ह्रीं भूम्याराढाभाषा सतहों दा श्री महालक्ष्मी राणी पुनः ओमां ह्रीं भूम्याराढाभाषा सतहों दा तानमङ्गलिजापोहितमयो भक्तानो वृद्धिविदात्माहेरणादित्यते योगशिवगमोरविद्युतपादेन आवृतदेयमास्तारङ्गमा वर्षज्ञानदापोहितानिः तानन्दपर्पयामि ग्रहावै प्रदत्तादुत्तमप्रदमाया व्यागन्धग्रहावै नानाग्निमिदते ग्रहावै प्रदत्तादुत्तमप्रदगन्धर्भारान्द्रधृगन्धरुट्टङ्गिरिगिने ईश्वरीं ग्रहोदानान्तां योगप्रेषितम् अर्थप्राप्तप्रेमिधातोक्ता
ब्राह्मणेत्रां भजेहमाद्यां जगदीश्वरीं तां यासा पद्मासंस्थां नीपलकटितरीवत्वरादाक्षी गम्भीरावर्तनाभस्त्रनदा शुभ्रस्तोत्तरीय लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिसुधासनाविदाहेवसादिके शरण्ये ब्रह्मगे गौरी नारायणमूर्ते ವರ್ಷ ಪ್ರತಿದ ವಿಶೇಷವಾಗಿ ಮಂತ್ರೋದೈತೆ ಗುಂಬುರ್ದಿದ್ದರೆ ಮಂತ್ರೋದಿದ್ದಾರೆ ಆನಂದ ಮತ್ತು ಆ ದೇವತಾ ಆರಾಧನೆ ಶಕ್ತಿ ಅನುಗ್ರಹ ಅನುಗ್ರಹ ಪ್ರಾಪ್ತಿಯಾವುದು ತುಂಬ ಇಂತನೇ ನಿತ್ಯವಾರಕ್ಕೆ ಪ್ರಾಪ್ತಿಯಾದಂತಾನೆ ಮಹಾವಿದ್ಯಾಲಯವಾದ ಗಣಪತಿ ಹವನ ಮಹಾಲಕ್ಷ್ಮಿ ದೇವರ ಆರಾಧನೆ ಪ್ರಕಾರವಾದ ಆ ಮಹಾಲಕ್ಷ್ಮಿ ಸ್ವೀಕಾರಗಳು ಹಿರಣ್ಯ ಮಕ್ಕಳು ವಿಶೇಷವಾದ ಮಹಾಲಕ್ಷ್ಮಿ ದೇವರ ಆರಾಧನೆಗೊಂಡು ಆವಾಹನ ಅರೆಗೊಳಂಗಿನ ಧ್ಯಾನಾವಾಹನಾದಿ ಷೋಡಶೋಪಚಾರ ಪೂಜೆ ಮಾತನಾಡುತ್ತಾರೆ ನಿಜಗಾವಲು ಪುತ್ರೋದಶಿಗೆ ಆಯುಷ್ಯ ಆಯುರಾರೋಗ್ಯ ರಚನೆ ಮತ್ತು ಎಲ್ಲ ರೀತಿಯಲ್ಲಿ ಉದ್ಯೋಗ ಮಾತ್ರ ಮುಂದೆ ಶಕ್ತಿ ಮಹಾಲಕ್ಷ್ಮೀ ದೇವಿಯನ್ನು ಭಾಳ ಅನುಗ್ರಹಿಸಾದ ಸಂಕಲ್ಪ ಮಾಡಿಕೊಂಡ ಐನ ಎಲ್ಲ ರೀತಿ ಇದೇ ಸಾಕು ಮಾದರಿ ಆರೋಗ್ಯ ಸುಖ ಸಂಪತ್ತು ನೆಮ್ಮದಿ ಅನುಗ್ರಹಿಸಾದ ಮಹಾಲಕ್ಷ್ಮಿ ಆರಾಧನೆ ಆಹಾರ ಉದ್ಯೋಗ ವ್ಯವಹಾರ ಇದನ್ನೇ ಉದ್ಯೋಗ ಕ್ಷೇತ್ರ ಬೆಳಗಾದ ಇದನ್ನ ಜೀವನ ಸಂಸಾರ ಎಲ್ಲರೂ ಬೆಳಗಾದ ಲಕ್ಷ್ಮೀ ಪೂಜೆಯ ಪೂರ್ಣ ಫಲನ दुर्गे देवी नमोस्ते महान समर्पयामि वादलवन् ओम स्वस्ति श्रद्धा मेधा यशः प्रज्ञा विद्या बुद्धिं श्रियं बलम् आयुष्यं तेजः आरोग्यं देहि मे परमेश्वरी महारथेरवादरुद्रति गोविंदा गोविंदा ब्रह्मण्य देवाय वो ब्राह्मणाय जगतिदाय कृष्णाय गोविंदाय Do